मातः सरस्वती पुनः पुनरेष नत्वा बद्धाञ्जलिर्किमपि विज्ञापयाम्यवेहि वाक्चेतसोर्मम तथा भव सावधाना वाचस्पतिर्वचसि न स्खलतो यथैते। लोकतन्त्रस्य युगेऽस्मिन् जनघोषणापत्रे उद्घोष्य यानि कार्याणि क्रियन्ते तानि प्रायः वैधानिकानि इति मन्यन्ते। वर्तमान राजस्थान सर्वकारेण जनघोषणापत्रे संस्कृतभाषायाः संस्कृतशिक्षायाः प्रोत्साहनार्थम् एवञ्च वैदिक संस्कृत शिक्षा बोर्ड संगठन निमित्तं संकल्पितमस्ति। वस्तुतः भाषायाः विषये जनाकांक्षाः याः भवन्ति तासाम् अपेक्षया सर्वकारस्य नीति कीदृशी अस्ति सा भाषायाः कृते आजीविकोपायदायिका अस्ति न वेति सर्वकारः अनन्तरं कस्याः भाषायाः कृते अवसरं दास्यति इति संकल्प्य भाषायाः ग्राह्यता आद्रियते। अन्येषु क्षेत्रेषु विकासादिकार्यक्षेत्रेषु राजमार्गनिर्माणेषु भवननिर्माणेषु सार्वजनिक भवननिर्माणेषु जनाकांक्षाः कीदृश्यः सन्ति ताः आधारीकृत्य प्रजानां विचारान् आधारीकृत्य शासकेन कार्याणि कर्तव्यानि भवन्ति। परं भाषायाः समुन्नति विषये शासकैः यन्निर्धार्यते तदेव अग्रे बहुवर्षेभ्यः अनन्तरं फलदायिनः भवन्ति इति मत्वा भाषायाः विकासः राज्याश्रितः भवति। बहूनि विश्वे उदाहरणानि सन्ति। यथा टर्की भाषायाः कृते कमाल पाशा कृतवान्। स एकस्मिन्नेव दिने टर्की भाषां राजभाषां कृतवान्। परं भारतस्य एतावत् वैविध्यमस्ति, अतीव विस्तृतता अस्ति, विविधता अस्ति। अतः बलात् एका भाषा भवतु इति कर्तुं न शक्यते। परं का भाषा अनन्तरं भविष्यति इत्यस्मिन् पक्षे विचाराः क्रियन्ते। तत् कृतमपि। यदि स्वतन्त्रतायाः पूर्वं यदि वयं चिन्तयामः तर्हि केचन विचाराः इतिहासे यथा आर्याः बहिर्प्रदेशादागताः इत्यादिकाः विचाराः तत्र शिक्षाव्यवस्थायां संश्लेषिताः, तथैव तत्सम तद्भव इत्यादि शब्दाः भाषाविषयेपि संश्लेषिताः। तत्सम शब्दाः के भवन्ति? संस्कृत सम शब्दाः एव तत्सम शब्दाः भवन्ति। परं संस्कृतस्य नाम बहिः गच्छेत् एवं संस्कृतस्य स्थाने तत्शब्दवाच्यं तत्पदेन संस्कृतभवाः तद्भवाः। परं संस्कृतस्य नाम बहिर्गच्छेत् किम् अभवत्? संस्कृतभवाः। तो संस्कृतस्य विस्मृतिः कथं स्यात्, अनन्तरम् आङ्ग्लभाषायाः आविष्कृतिः समाजे कथं स्यात्, स्वीकार्यता कथं स्यात्, प्रशासने कथं स्यात्, तदर्थम् एवम् आचरितम्। इदानीमपि संवैधानिक उपायेषु यदि अस्माकम् ऑफिशियल लैंग्वेज हिंदी भाषा अस्ति संविधाने, यथा हि आर्टिकल 343 मध्ये एवं व्यवस्थितमस्ति
तथैव 351 मध्ये एतदागतम् अस्ति यत् हिंदी भाषायाः प्रसारार्थं राज्यं कार्यं करिष्यति, पुनश्च तस्य प्राथमिक शब्दस्रोतः संस्कृतं भविष्यति इति नीति निर्देशक तत्वम् अंगीकृत्य शिक्षा राज्यस्य एवं संघस्य उभयोः विषयः अस्ति। अतः राज्यं कार्यं करोतु, संघः कार्यं करोतु, किंतु तत्सम तद्भव इत्यनयोः पदयोः स्थाने संस्कृत सम संस्कृत भव इति भाषाक्षेत्रे शब्दद्वयमेव प्रचलितं भवेत् चेत् संस्कृतस्य प्रचारार्थं प्रसारार्थं संस्कृतस्य नाम सर्वत्र यदि छात्रेषु गृह्यते तर्हि संज्ञा शब्दम् आश्रित्य या संज्ञा सा फलवती फलदायिनी भविष्यति। यदि संज्ञा शब्दः नास्ति, तत्समिति संज्ञा शब्दः एव नास्ति, तर्हि फलं कुतः लभ्यते? सर्वनाम शब्देन फलं न आगमिष्यति, संज्ञा शब्देन फलं प्राप्तुं शक्यते। अतः तत्सम तद्भव इत्यनयोः स्थाने संस्कृत सम संस्कृत भव इति शब्दद्वयं कल्पनीयं, प्रचारणीयं, प्रसारणीयं च सर्वेषु पाठ्यपुस्तकेषु। अनेन सह एव प्रशासने या भाषा अस्ति, न्यायालये या भाषा अस्ति, राज्यस्य मुख्यजनानां या भाषा भवति, सा भाषा समाजे आद्रियते। अतः तत्क्षेत्रेपि प्रशासने संस्कृतं कथं स्यात्, न्यायालयेषु संस्कृतं कथं स्यात्, राज्याधिकारिषु नेतृषु संस्कृतं कथं स्यात्, एतस्मिन् विषये यदि वयं विचारं कृत्वा एतस्य जीविकोपयोगितां स्थापयामः तर्हि यद्यदाचरते श्रेष्ठस्तत्तदेवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनु वर्तते। यदि कोऽपि राजनेता यादृशं वस्त्रं धारयति तादृशमेव जनाः तस्य अनुकरणं कुर्वन्ति। स यादृशीं भाषां वदति तादृशीमेव भाषाम् अन्ये जनाः वदन्ति। तस्य मुखे ये संज्ञाशब्दाः सन्ति तान् संज्ञाशब्दानेव तस्य उत्तराधिकारिणः वदन्ति। अतः अस्माकं मूलरूपेण संज्ञाशब्दाः के भवेयुः इति अस्माभिः चिन्तनीयमस्ति। वस्तुतः एतद् अस्माकं संवैधानिकं दायित्वम् अस्ति यत् आर्टिकल 351 मध्ये राजभाषायाः संपोषणार्थम् ऑफिशियल लैंग्वेज संपोषणार्थं प्रचारार्थं प्रसारार्थं राज्येन ये प्रयासाः करणीयाः तेषु मुख्यरूपेण प्राथमिक शब्दस्रोतः संस्कृत भाषायाः शब्दाः भवन्तु इति प्राथमिक शब्दस्रोत विषये यदि वयं विशेषाग्रहं कुर्मः चेत् किं करणीयं? तत् करणीयं किं? यथा हि एतदपि मम विचारे वर्तमान मुख्यमंत्री महोदयः यथा 19 शकाब्दे ईस्वीयाब्दे राजस्थानी भाषायाः कृते प्रशासनिक प्रतियोगितासु 40 अंकानां प्रविधानं कृतवान्, तथैव यदि संस्कृतस्य कृते यदि 20 अंकानामपि प्रविधानं भवति चेत् संस्कृतं पुनः मुख्यधारायाम् आगमिष्यति। यतोहि प्रशासकाः संस्कृतं पठित्वा एव भविष्यन्ति। तेषां मुखे तेषाम् आचरणे ये शब्दाः समागमिष्यन्ति तेषामेव शब्दानाम् अन्ये जनाः अनुकरणं कुर्वन्ति। अतः देवनागरी लिपि भवतु
राजस्थानी भाषायाः कृते अपि स्थानं भवतु। यथा छत्तीसगढ़ मध्ये अस्ति, तत्र प्रतियोगितापरीक्षायाम् ईस्वीयाब्दे 18 शकाब्दे प्रविधानं कृतम् आसीत् यत् 200 भाषाविषयकं प्रश्नपत्रं भवति 200 अङ्कानां। तत्र 50 अङ्कानां हिंदी कृते, 50 अङ्कानां संस्कृतस्य कृते, 50 अङ्कानां आङ्ग्लभाषायाः कृते, एवञ्च 50 अङ्कानां स्थानीयभाषा छत्तीसगढ़ी कृते व्यवस्था कृता। तथैव राजस्थाने भी प्रशासनिक प्रतियोगिता परीक्षासु 50 अङ्कानां संस्कृतस्य, 50 अङ्कानां हिन्द्याः, 50 अङ्कानां राजस्थान्याः, 50 अङ्कानां आङ्ग्लभाषायाः कृते स्थानं दीयते चेत् उत्तमम् एकं कार्यं भवितुम् अर्हति। एतेन राजस्थानी भाषायाः कृते अपि वैधानिकता किम् अस्ति यत् एवं तत्र तर्कः प्रदत्तः न्यायालये यत् राजस्थानी भाषायाः कृते कापि लिपि निर्धारिता नास्ति। तस्मात् अपि और पुनश्च 8म्याम् अनुसूच्यां संविधानस्य एषा भाषा नास्ति। तस्मात् कारणात् एतस्याः प्रश्नाः प्रष्टुं न शक्यन्ते इति कृत्वा यद् अस्माकं न्यायालये यः विचारः राजस्थानी भाषायाः प्रोत्साहनार्थं विकासार्थम् आसीत् स स्थगितः। स पुनः यतोहि लिपि तु हिंदी भाषायाः अपि लिपि देवनागरी अस्ति, नेपाली भाषायाः अपि लिपिः देवनागरी अस्ति, मराठी भाषायाः अपि लिपिः देवनागरी अस्ति, तथैव राजस्थानी भाषायाः अपि लिपिः देवनागरी एव अस्ति। अतः देवनागर्याः ज्ञानं यद् आवश्यकमस्ति तद् ज्ञानं तस्य परीक्षणं वयं राजस्थानी शब्दसम्पदा माध्यमेन कुर्मः इति कृत्वा यदि राजस्थानी भाषा पुनः लिपिज्ञान परीक्षणार्थं संस्थाप्यते चेत् तदपि उत्तमं भवति। पुनश्च अस्मिन् कोरोना कालमध्येपि मुख्यमंत्री महोदयः एकां चिन्तां प्रकटितवान्। स्वामी विवेकानंद जयन्त्युत्सव अवसरे देशस्य मूर्धन्य विद्वद्भिः सह स एकां चर्चां प्रस्थापितवान् यत् संस्कृते छात्राः न आयान्ति, एतस्याः कारणानि उपायांश्च सर्वकाराय यदि उच्यन्ते चेत् उत्तमं भवति। तदर्थं संस्कृत अकादमी एतस्य कार्यक्रमस्य आयोजनं कृतवती। तत्र कला संस्कृति मंत्री महोदय अपि बहु सम्यक् प्रकारेण संस्कृतस्य वैश्विकतां और विश्वस्वीकार्यतां प्रकटय्य सम्यक् प्रकारेण अस्माकं संस्कृतजनानां सर्वथा उत्साहवर्धनं कृतवान्। तत् कार्यम् इदानीम् अवशिष्टं। यदि वयं विचारयामः, यदि मुख्यमंत्री महोदयाय एषः प्रस्तावः संवैधानिकः प्रस्तावः प्रदीयते यत् संस्कृत सं संस्कृत भव इति पदद्वयस्य उपयोगः पाठ्यपुस्तकेषु तत्सम तद्भव इत्यनयोः पदयोः स्थाने भूयात्। प्रशासनिक प्रतियोगिता परीक्षासु राजस्थानी भाषा पुनः संस्कृतस्यापि स्थानं भवेत्। तृतीयञ्च संस्कृतस्य इदानीं वस्तुतः प्रचाराय दयनीय स्थिति अभवत्। यद्यपि अकादमी माध्यमेन बहु प्रयासाः क्रियन्ते, आधुनिक तकनीक उपयोग माध्यमेन प्रसारार्थं संरक्षणार्थं सर्वाणि कार्याणि क्रियमाणानि सन्ति, तथापि नूतनाः बालकाः कथम् आगच्छेयुः, तदर्थम् एतस्याः भाषायाः आजीविकोपयोगितां यदि वयं संस्थापयामः और तदर्थञ्च प्रशासनिक प्रतियोगिता परीक्षासु एतस्य स्थानं स्थापयामः, एतस्य व्यावहारिकतां वयं स्थापयामः, तर्हि आदिवासिनाम् आदिकालात् आदिकवेः इयं भाषा। पुनः इदानीमपि क्रौञ्चः मृतः नास्ति। यत् क्रौञ्च मिथुनादेकम् अवधि काममोहितम्
इदानीमपि करुणारसः संस्कृते तादृश एव अस्ति। अधिकाधिकं पठित्वापि अधिकाधिकं भूत्वापि संस्कृतस्य प्रस्थानबिन्दुं यदि वयं चिन्तयामः तर्हि प्राथमिकबिन्दुः अयमेव अस्ति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। मध्येपि एतम् अंगीकृत्य एव विचाराः संस्कृतम् असंस्कृतं भवति न कदापि, परं यदि जनाः असंस्कृता भवन्ति तान् पुनः संस्कृतान् कर्तुं संस्कृतस्य सामर्थ्यम् अस्ति। एषः एतत् राजभाषायाः प्राथमिक शब्दस्रोतः शुष्कं न भवेत्, तदर्थम् अस्माभिः राज्यपक्षतया, यतोहि भाषा तु राज्याश्रिता एव शोभते। राज्यमुखे यदि भाषा नास्ति, राज्याश्रिता भाषा नास्ति, तर्हि सा भाषा स्थातुं न शक्यते। अन्य एकः पक्षः अस्ति यत् आजीविकोपयोगितायाः कृते यदि अन्या भाषायाः अनिवार्यता अस्ति, एषः वस्तुतः ग्राह्यं नास्ति। एषः वस्तुतः मानवाधिकाराणाम् उल्लङ्घनम् अस्ति। यद् स्थानीयजनानां कस्यापि देशस्य राष्ट्रस्य स्वकीय राष्ट्रभाषा न भवति, अन्यस्य राष्ट्रस्य भाषा अनिवार्य भाषा भवति, एतद् अस्माकं स्वतन्त्रतायाः कृते, मानवाधिकाराणां कृते प्रतिकूला स्थितिः अस्ति। किमपि जनाः न इच्छन्ति, केवलं राज्यं यदि चिन्तयति यत् वयम् एतस्यां दयनीयां स्थितिं परिवर्तयितुं यदि वयं यथा अस्माकं जनघोषणापत्रे अस्माभिः सङ्कल्पितमस्ति तादृशं यदि वयं कार्यं कुर्मः चेत् निश्चप्रचं संस्कृतभाषा, संस्कृतशब्दसम्पदा, मूलरूपेण संस्कृतभाषा एव न, शब्दसम्पदा संस्कृतस्य अस्ति, सा अविच्छिन्ना एवञ्च अक्षीणा शब्दसम्पदा अस्ति। एतस्य निधिः महान् निधिः अस्ति। अतः तं निधिं स्वीकृत्य वयं यत् मौक्तिकान् तत्र निस्सारयामः, रत्नान् वयं निस्सारयामः, जनान् प्रति बोधयामः, एतानि रत्नानि अस्माकं मौक्तिकानि अस्माकं हस्ते पुनः सन्ति, अस्माकं मुखे संस्कृतशब्दसम्पदायाः मौक्तिकानि पुनः अस्माकं मुखे सन्ति इति तत्र सुनिश्चितं कुर्मः, तर्हि निश्चप्रचं वयं स्वकीयान् तत्र संवैधानिकानि कृत्यानि पूरयिष्यामः। जनघोषणापत्रस्य ये अस्माकं सङ्कल्पाः तान् पूरयिष्यामः। पुनश्च राजस्थानस्य यत् नेतृत्वमस्ति सम्पूर्णदेशे तत्र कथं ग्राह्यं भवति तदर्थं वयं किञ्चित् करिष्यामः। एवञ्च सर्वोन्नतं यत् कीदृशं करणीयं केनापि राज्येन, यथा राजस्थानेन कृतं भारते संस्कृतस्य कृते, तदर्थं वयं करिष्यामः इति। यतोहि राजस्थानस्य संस्कृते न केवलम् एकः विभागः प्रेरणास्पदः सर्वेषां कृते अस्ति, परम् इदानीं क्षीयमाणम् अस्ति। वर्षेभ्यः किञ्चित् एषा न्यूनता अस्ति। यद्यपि सर्वं तत्र सर्वकारस्य ध्याने अस्ति, तस्मिन् विषये किमपि अहम् अधिकं न वदिष्यामि, परं तत्र एकमपि पदं विश्वविद्यालयेषु भवति। सामान्यविश्वविद्यालयेषु, महाविद्यालयेषु, राजस्थान संस्कृत विश्वविद्यालये, संस्कृतशिक्षाविभागे कुत्रापि संस्कृत नाम्ना यत् पदमस्ति, कस्यापि पदमस्ति, तत् पदं नियमैः पूर्यते, रिक्तं न भवेत्। तदर्थं यदि कार्यं क्रियते, पुनश्च अवसरस्य उपलब्धताम् अंगीकृत्य एव जनाः भाषां प्रति आगमिष्यन्ति, तो भाषायाः आजीविकात्वं साधयितुम्, उपयोगित्वं साधयितुम् अस्माभिः राज्याश्रयेण एव प्रयासाः करणीयाः सन्ति इति एकः पक्षः अस्ति। पुनश्च यथा हि राजस्थान संस्कृत अकादमी माध्यमेन जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालय माध्यमेन एवञ्च राजस्थान संस्कृत शिक्षा निदेशालय माध्यमेन यानि कार्याणि क्रियमाणानि सन्ति और तेषां सर्वेषां संयुक्त तत्त्वावधाने इयं व्याख्यानमाला आयोज्यते। तदर्थम् एतादृशानि अपि कार्याणि अस्माकं कृते संस्कृतस्य एवञ्च किम् अधिकं वद्मः राजभाषायाः प्राथमिक शब्दस्रोत सः
पुनः अनवच्छिन्नता भवेत्, निरन्तरता भवेत्, तदर्थं सर्वेषां मुखे संस्कृतं भवेत्, तदर्थं अस्माभिः एतादृशानि तत्र संवैधानिकानि कार्याणि क्रियन्ते चेत् निश्चप्रचं वयं संस्कृतं पुनः तादृशमेव श्रोष्यामः और इतोपि पूर्वं यद् आसीत् ततोपि अधिकतया नूतनतया च वयं संस्कृतस्य आश्रयं गृहीष्यामः इति उक्त्वा तत्र संस्कृत अकादमी निदेशक महोदयाय बहु धन्यवादान् ज्ञापयित्वा अवसरः मह्यम् एतस्य विचारस्य प्रकटीकरणार्थं प्रदत्तः, तदर्थम् अहं कृतज्ञोऽस्मि, अनुगृहीतोऽस्मि। धन्यवादः। नमस्ते।